वेत्ताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमत्यभावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानभञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारम् कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरस्त्रशं दीनजनावननीक्षं पवनतपः पापपुञ्जमत्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरनिहनिखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। वेत्ताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमत्यभावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानभञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारम् कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरस्त्रशं दीनजनावननीक्षं पवनतपः पापपुञ्जमत्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरनिहनिखिलान् भोगान् भुङ्क्त्वा श्रीरामभक्तिभाग् भवति। वेत्ताखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमत्यभावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानभञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारम् कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरस्त्रशं दीन
दीनजनावननीक्षं पवनतपः पापपुञ्जमत्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरनिह निखिलान् भोगान् भुङ्क्त्वा श्रीराम भक्तिभाग् भवति। वेदाखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यक्षम् सीतापतिदूताद्यं वातात्मजमद्यभावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानभञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारम् कम्बुकलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरस्त्रशम् दीनजनावननीक्षं पवनतपः पापपुञ्जमत्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरनिह निखिलान् भोगान् भुङ्क्त्वा श्रीराम भक्तिभाग् भवति। वेदाखिलविषयेच्छं जातानन्दाश्रुपुलकमत्यक्षम् सीतापतिदूताद्यं वातात्मजमद्यभावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानभञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारम् कम्बुकलमनिलदिष्टं बिम्बज्वलितोष्ठमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरस्त्रशम् दीनजनावननीक्षं पवनतपः पापपुञ्जमत्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यम् चिरनिह निखिलान् भोगान् भुङ्क्त्वा श्रीराम भक्तिभाग् भवति। इति श्रीमद्शङ्कराचार्यकृतौ हनुमत्पञ्चरत्नम्।